यस्यच्छायामृतं यस्य मृत्युः कस्मै देवाय हव्युषा विधेम। ॐ यः प्राणतो निविशतो महित्वैकैराजा जगतो बभूव। य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हव्युषा विधेम। ॐ येन द्यौ रुद्रा पृथिवी च दृढा येन स्वस्थभितं येन नाकः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हव्युषा विधेम। ॐ प्रजापतिर्न त्वदितानन्यो विश्वा जातानि परिता बभूव। यत्कामास्ति जोमस्तन्नो अस्तु वयम्